ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्रागिवीयप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 11 पाठः गतपाठः प्रवृत्तः। तत्र 11 पाठस्य आरम्भे अस्माभिः पठितं तदेव यत् वार्तिकं विगतपाठे अस्माभिः पठितं नाम आरब्धमासीत् ओकार भकारादौ सुपि सर्वनाम्नष्टेः प्रागगच् अन्यत्र तु सुबन्तस्य टेः प्रागगच् इत्येतस्मिन् विषये पठितम् इत्येतस्य वार्तिकस्य उदाहरणानि च अस्माभिः तत्र दृष्टानि। तत्र युवकयोः आवकयोः युष्मकासु अस्मकासु युष्मकाभिः अस्मकाभिः इत्यादीनि उदाहरणानि तत्र दृष्टानि। ओकार इत्यादि कुतः त्वयका मयका इत्यादीनि प्रत्युदाहरणानि अपि तत्र दृष्टानि इति प्रत्युदाहरणद्वयं दृष्टम्। अग्रे तत्र वार्तिकान्तरम् अस्माभिः पठितम् अकच् प्रकरणे तूष्णीमः कां वक्तव्यः इति। तत्र नाम तूष्णीं शब्दस्य काम् इति आगमः वक्तव्यः इति तस्य अर्थः दृष्टः। तूष्णिकाम् आस्ते इति रूपं तत्र अस्माभिः दृष्टम्। ततः शीले कोमलोपश्च इति वार्तिकम् अग्रिमं पठितम्। तूष्णीं शीलः तत्र एतस्मिन् अर्थे तूष्णीकः इति शब्दः साधितः। अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इत्यत्र तिङश्च इत्यपि अनुवर्तते, अतः तिङन्तात् अकचः उदाहरणम्। पचतकी जल्पतकी इति पठितम्। पुनश्च तत्र कस्य चदः इत्यस्य च उदाहरणद्वयं। धकितः हिरकुत् कान्ताव्ययस्य दकारः अन्तादेशः स्यात् अकच्च, अतः धकित हिरकुत् इति रूपद्वयं साधितं। ततः कुत्सिते इति सूत्रं पठितम्। येन धर्मेण कुत्स्यते वस्तु तद्धर्मयुक्तार्थः विधायिनः प्रातिपदिकात् स्वार्थे प्रत्ययः स्यात् इति तस्य अर्थः दृष्टः। कुत्सितः अश्वः अश्वकः इति तत्र रूपं साधितं। ततः संज्ञायां कन् इति रूपम् इति सूत्रम् अग्रे अस्माभिः पठितम्। तत्र तस्य तदेव कुत्सार्थयुक्ता संज्ञा यदि गम्यमाना स्यात् तर्हि प्रातिपदिकात् कन् इति प्रत्ययः भवति। कुत्सितः शूद्रः शूद्रकः इति पठितं। कुत्सितः राधः राधकः इति च उदाहरणं तत्र साधितं। ततः तत्र अनुकम्पायाम् इति सूत्रम् अस्माभिः पठितम्। अनुकम्पायुक्तार्थः विधायिनः स्वार्थे कत् प्रत्ययः भवति इति तस्य अर्थः दृष्टः। अनुकम्पा दया भवति इति उक्तम्। तत्र पुत्रकः इति रूपं साधितं। तत्र अनुकम्पितः पुत्रः इति तस्य अर्थः भवति इति च अस्माभिः पठितम्। तदनन्तरं सूत्रम् अस्माभिः आरब्धं नीतौ च तद्युक्तात् इति। नीतौ च तद्युक्तात् इत्यस्य सूत्रस्य तत्र अर्थः अस्माभिः दृष्टः मूले एव। तत्र उक्तं सामदानरूपा नीतिः तस्यां गम्यमानायाम् अनुकम्पायुक्तात् कप् प्रत्ययः स्यात्। अनुकम्पायुक्तात् शब्दस्वरूपात् इति सूत्रस्य अर्थः दृष्टः।
गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। आदिना भेददण्डयोर्ग्रहणं नाम सूत्रे नाम सूत्रार्थकरणसमये सामदानादिरूप आदि इति यत् पठितम् अस्तु, इदं पठितं। तदनन्तरं तद्युक्तात् इत्येतद्व्याचष्टे अनुकम्पायुक्तादिति अव्ययसर्वनाम्नां टेः प्राक् इति चानुवर्तते। कस्यचिदः इति च इति एतावान् विषयः अस्माभिः तत्र दृष्टः। वस्तुतः अनुवृत्त्यादिकमेव अस्माभिः गतसूत्रे चर्चितं। सूत्रस्य तत्र अर्थनिमित्तम् अर्थकरणार्थं के ये अंशाः अपेक्षिताः ते च अंशाः चर्चिताः। सूत्रार्थः अद्य अस्माभिः वस्तुतः अग्रिमे पाठे पठनीयः वर्तते, द्रष्टव्यः वर्तते। तत्र एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च 11 पाठः गतपाठे प्रकरणस्यास्य प्रवृत्तः। अधुना तावत् तद्धितेषु प्रागिवीयप्रकरणस्यास्य तत्र 12 पाठः अस्माकं क्रमे आरब्धः भवति। तत्र अस्य 12 पाठस्य आरम्भे वयं नीतौ च तद्युक्तात् इत्यस्य सूत्रस्य अर्थं पश्यामः। तत्र मूले अर्थः उक्तः एव। नीतिः या वर्तते तस्यां नीत्यां गम्यमानायाम् अनुकम्पायुक्तात् कप् प्रत्ययः स्यात् इति। तत्र उदाह्रियते हन्तते धानका इति। मूले पश्यामः उदाहरणं हन्तते धानकाः एवं किल। कथयति दास्यन्ते इति शेषः इति कथयति। हन्त इति अव्ययम् अनुकम्पाद्योतकं हन्त। अरे अरे अथवा वयं कदाचित् मुखेन एतादृशं शब्दं कृत्वा वदामः अरे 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 एवं कथयामः खलु। अतः इदं यदव्ययं वर्तते अनुकम्पाद्योतकं वर्तते। कुतः कथयति अग्रे हन्त हर्षेऽनुकम्पायाम्। वस्तुतः खेदप्रकटने कदाचित् हन्त इति अव्ययं प्रयुज्महे। वस्तुतः तथा नास्ति मानवः। अमरकोशकारः कथयति हन्त इति हर्षार्थे अनुकम्पार्थे च भवति इति कथयति। हन्त इति अदन्तं नाम अव्ययमेव हन्त इत्यस्य अव्ययत्वमेव। कथयति हे पुत्र इति शेषः। हन्त हे पुत्र ते धान्यकाः अनुकम्पायुक्ताः धानाः इत्यर्थः। कोऽर्थः? अर्थात् तत्र कश्चन तादृशः वर्तते पुत्रः वा अथवा ज्ञातिः सम्बन्धी वा कश्चन वर्तते। सः दयायाः पात्रम् अस्ति। तस्य कृते अत्र धानकानां दानेन अथवा तस्मिन् धानकानां दानेन तस्मै धानकानां दानेन तस्मिन् दया अनुकम्पा वा क्रियमाणा वर्तते। अतः तादृशप्रसङ्गे इदम् उदाहरणम् उच्यमानं वर्तते। हन्त ते धानकाः। अतः अत्र तदेव नाम दया अत्र प्रकट्यमाना वर्तते। एषा अपि एकप्रकारेण काचित् नीतिः। यथा नीतौ च तद्युक्तात् तदेव सूत्रार्थे उक्तं खलु।
अनुकम्पायुक्तात् कप्रत्ययः स्यात्। नीतिः गम्यमाना स्यात् तेन सह अनुकम्पा, यतः अनुकम्पायाम् इत्यतः नाम तस्य सूत्रस्यापि अत्र अनुवर्तनम् अस्ति खलु। नाम वस्तुतः नीतिः गम्यमाना स्यात्, सामदामदण्डभेदाः इति सन्ति खलु, तेषु काचित् नीतिः तत्र जायमाना स्यात्, परन्तु अनुकम्पा दयाभावः अपि तत्र स्यात्। एवं खलु अग्रे कथयति। धानाशब्दात् कप्रत्यये केणः इति ह्रस्वे, एवं खलु, धाना इति टाबन्तः, तदनन्तरं कप्रत्ययः भवति, केणः इति ह्रस्वे, तेन ह्रस्वः भवति, धान का इति स्थितिः खलु जायते। कथयति ह्रस्वे कान्तात् टापि, नाम क प्रत्ययान्तात्, न तु क इति व्यञ्जनान्तात्, सम्यक्, कान्तात् टापि, तर्हि धानका इति स्थितिः जायते खलु। कथयति अभाषितपुंसकाच्च इति विकल्पात् पक्षे इत्वा भावः, अभाषितपुंसकाच्च इति इत्वा भावविषयः अस्माभिः पूर्वं पठितः वर्तते, नाम विकल्पेन। अतः हन्तते धानकाः इत्यपि प्रयोगः भवितुमर्हति, हन्तते धानिकाः इत्यपि प्रयोगः अत्र कर्तुं शक्यते इति व्याख्यात्र स्मारितम्। मूले अविशेषात् नोक्तः, परन्तु पठितः विषयः स्मारितः। समीचीनम्। अग्रे कथयति एहकीति, नैव गुडकाः इत्यपि वर्तते खलु। आम् आम्, तर्हि तस्यापि सिद्धिः तदेव। गुडशब्दात् कप्रत्यये गुडक, सुप्रत्यये सति नैव टापि सति गुडकाः इति, अथवा पुल्लिङ्गे एव अयं शब्दः स्वीकार्यः, तर्हि बहुवचनस्य रूपम् इदं द्रष्टव्यं, गुडकाः इति। समीचीनम्। वस्तुतः गुडशब्दः पुल्लिङ्गे एव अत्र स्वीकृतः, अतः तस्य बहुवचनमिदमिति अस्माभिः ज्ञातव्यम्। अत्रापि तदेव, नीतिः, काचिद् अनुकम्पा इति एतादृशाः अर्थाः गम्यमानाः सन्ति। अतः इदं प्रयुज्यते कस्मिंश्चित् प्रसङ्गे। हन्त ते गुडकाः इति वा कथयामः। अग्रे वर्तते एहकी इति, एवं खलु। कथयति एहि इति तिङन्तसेटेः प्राक् अकच्, एवं किल। तत्र यद्यपि सूत्रेण कप्रत्ययः उक्तः, परन्तु प्रकृते नीतौ च तद्युक्तात् इत्यनेन किमुक्तं पश्यन्तु। तत्र नीत्यां गम्यमानायाम् अनुकम्पायुक्तात् कप्रत्ययः स्यात्, परन्तु तत्र यदि तिङन्तपदं किमपि वर्तते तत्र तु अकजा भाव्यम्, यतः तस्य अपि अत्र सम्बन्धः वर्तते, वा न वा। कप्रत्ययः स्यात् इति तु सामान्येन सूत्रार्थे उक्तं। पूर्वं ये अधिकाराः अस्माभिः उक्ताः वर्तन्ते ते यथा यथम् अत्र प्राप्ताः भवेयुः इति भावः। नाम अव्ययशब्दः वर्तते, यदि सर्वनामशब्दः यदि वर्तते तर्हि तत्र अकच्, तद्भिन्नः चेत् कप्रत्ययः एव। प्रागिवात्कः तस्य अनुवर्तनं भवत्येव। अत्र अर्थः वर्तते वस्तुतः केवलः। अतः तत्र तस्यां गम्यमानायाम् अनुकम्पायां युक्तात् यथा विहितं प्रत्ययः स्यात् इति सूत्रार्थः यदि क्रियेत तर्हि अध्येतुः एषा भ्रान्तिः न स्यात् यत् एहि इत्यत्र अपि कप्रत्ययः कुतो न, एहिक इति कुतः न स्यात्, एवं खलु। अतः अत्र अकजेव, तदेव कथयन् अस्ति। एहि इति तिङन्तस्य टेः प्रागगच अव्ययसर्वनाम्नाम् इत्यतः तिङश्च इत्यनुवृत्तेः इति भावः।
तस्मात् अत्र अकच अपि अनुवर्तते एतत् सूत्रं प्रति तिङश्च इति च सूत्रमत्र अनुवर्तते। अतः तिङन्तं यदि तर्हि तत्र अकचः एव प्रवृत्तिः भविष्यति। एहि अर्थात् आगच्छ, एवं किल। इदमपि कस्मैचित् पुत्राय वा अथवा यस्मिन् दया प्रकट्यमाना वर्तते तस्य कृते अतीव विनम्रतया एहि एतादृश कारुण्य अथवा अनुकम्पायुक्तस्वरेण कस्यचित् आह्वानम् अत्र वर्तते, तस्मिन् क्रियापदे कृतं वर्तते। अतः अर्थः अत्र वर्तते, विधानमपि एतेन एव, परन्तु अनुवृत्त्या तत्र अकजादयः गृह्यन्ते इति भावः। अग्रे अद्धकी इति अस्ति, एवं किल। अद्धकी इत्येव वर्तते। खाद इति अर्थः, अद्भक्षणे इति धातुः भवति। गत उदाहरणेपि धातुः भवद्भिः गृहीतः स्यात्। एहि इत्यत्र इणगतौ इति धातुः भवति, तस्य लोटि मध्यमपुरुषस्य एकवचने इदं क्रियापदं भवति। अद्धि इत्यत्र अद्भक्षणे इति धातुः भवति, तस्य धातोः तत्र नाम लोटि उत्तमपुरुषस्य एकवचनम् इदम् अत्र भवति। समीचीनम्। अतः तत्र अद्धि इति यद्रूपं वर्तते तत्र अकच भवति। अद्ध अक् इ अद्धकी इति। खाद इति अनुकम्पाभावेन उच्यते। तत्र काचित् नीतिः अपि भवति। किमर्थं खादनीयम् इत्यत्र सामदामदण्डभेदेषु किञ्चित् भवत्येव लक्ष्यम्। एहि इत्यत्र अनुकम्पा प्रकटिता चेत् सामदामदण्डभेदादयः केचन मनसि प्रचलन्तः सन्ति तस्य किमपि, तस्मात् साधयिष्यति सः तावदेव। अतः एव दया प्रकट्यमाना वर्तते। सः अनुकूलो भवतु वा अथवा किमपि सः अस्माकं कार्यं किमपि साधयेत् इति किमपि तत्र उद्देश्यं भवत्येव। नीतिः काचित् भवति, अतः एव तत्र नीतौ सत्यां दयापि तत्र गम्यमाना स्यात्। कदाचित् तादृशी स्थितिः जीवने पश्यामः वयं। धर्मस्य करणाय सामदामदण्डादयः आश्रयणीयाः भवन्ति। तत्र क्वचित् दण्डः दातव्यः चेदपि तस्य दण्डस्य पृष्ठे दयाभावः भवति, नैव अस्य जीवनं कदाचित् अग्रे गत्वा उत्तमं स्यात्। एतादृशाः भावाः तत्र भवन्त्येव। अतः आहत्य यः अर्थः अपेक्षितः सः सर्वत्रापि, नाम यः अर्थः अत्र चर्च्यमानः वर्तते तस्य अत्र सर्वत्रापि अस्माभिः विनियोगः द्रष्टव्यः, कर्तव्यः वा। समीचीनं। ततः अग्रे किमुच्यते पश्यामः। अद्धि इति तिङन्तस्य टेः प्रागगच इति तु जातम्। अग्रे कथयति पूर्वेणेति, पूर्वेण अनुकम्प्यमानात् प्रत्ययः इति। कस्मिन् विषये कथयति अनुकम्पायाः तद्विषयत्वात् इति भावः। नाम अनुकम्पार्थस्यापि अत्र प्रवृत्तिः भवति। नैव गतसूत्रम् अनुकम्पायाम् इति यद्वर्तते तेन अनुकम्पायाः तद्विषयत्वात् इति भावः। मूले किमुक्तं पूर्वेण अनुकम्प्यमानात् प्रत्ययः। अनेन तु परस्परासम्बन्धेऽपि विशेषः इति क्षन्तव्यः। परस्पर इति नास्ति, अशुद्धं पठन्नस्मि। परम्परासम्बन्धेऽपि इति विशेषः। किं विवक्षितं नाम इह नाम अस्मिन् सूत्रे। एवं खलु कथयति पुत्रः साक्षात् अनुकम्प्यः
तद्वारा धानाः अनुकम्पायुक्ताः इति भावः। एवं खलु? नाम वस्तुतः द्वयोः अपि सूत्रयोः सम्मेलनेन तत्र कश्चन विशिष्टार्थः अन्योपि अत्र अवगतः भवति इति किं कथयति तदेव पुत्रः साक्षात् अनुकम्प्यः, साक्षात् पुत्रः अनुकम्प्यते, तद्वारा धानाः अनुकम्पायुक्ताः इति भावः। नाम धानाः ये सन्ति ते धानाः अपि परम्परया अनुकम्पायुक्ताः भवन्ति। तर्हि अत्र धानेषु धानास्तु जडाः भवन्ति, तेषु का अत्र अनुकम्पा वा न वा? तर्हि तत्र प्रकारान्तरेण समन्वयनं कर्तव्यम्, उपचारेण समन्वयनं कर्तव्यम्। अर्थात् कस्यचित् वस्तुनः उचितः प्रयोगः, समुचितः प्रयोगः यः भवति तस्य समुचितः प्रयोगः तस्य वस्तुनि अपि काचित् अनुकम्पा एव वर्तते। यथा उदाहरणाय वदामि, प्लास्टिक् इति भवति खलु अद्यत्वे धातुविशेषः यः प्राचुर्येण दृश्यते, तद् वयं ज्वालयामः यदि सर्वं नष्टं, नाशः एव वर्तते। तस्य कृते वयं क्वचित् तस्य निपातनं कृत्वा अर्थात् द्रवीकरणं कृत्वा क्वचित् तस्मादेव वस्त्वन्तरं निर्मामः, उत्पीठिकां वा आसन्दं वा निर्मामः, तर्हि तस्य वस्तुनः अपि शोभा वर्तते, अस्माकीनमपि कार्यं सिद्धं भवति। एतादृशम् अत्र विवक्षितं स्यात् इति अनुमिनोमि, अन्यत्तु भवन्तः अपि चिन्तयिष्यन्ति। नाम अन्यथा धानासु कीदृशी अनुकम्पा कथं वा सम्भवेत्? अतः पुत्रः अस्ति, सः अनुकम्प्यः, तद्वारा नाम तन्मूलकेन तन्माध्यमेन धानाः अनुकम्पायुक्ताः भवन्ति इति अपि तत्र उक्तं। नाम योग्याय अपेक्षिताय सः तद् न क्षिपति, न नाशयति, सम्यक्तया धानानाम् उपयोगम् अथवा उपभोगं करिष्यति इति कृत्वा धानाः अपि अनुकम्पायुक्ताः जाताः इति अत्र व्याख्यात्रा एव ग्रन्थकारेण उच्यमानं वर्तते। एवं किल? अस्मिन् सूत्रे एतावानेव विशेषः भवति। अग्रिमं सूत्रम् अधुना प्रविशामः। अग्रे सूत्रं वर्तते बह्वचो मनुष्याणां नष्टज्वा इति। समीचीनं। तत्र बह्वचः इति एकं पदं वर्तते, पञ्चम्यन्तम् इदं पदं भवति। मनुष्यनाम्नः इति द्वितीयं पदं वर्तते, अत्रापि पञ्चमी विभक्तिः एकवचनं च अस्ति। ठज्वा, ठच् इति प्रथमान्तं भवति, वा इति विकल्पद्योतकम् अव्ययं भवति। तत्र कथयति ग्रन्थकारः, व्याख्याता कथयति आदौ ठज् इति छेदः, नाम ठच् इति पृथक् वर्तते, वा इति पृथक् वर्तते, सर्वनाम्नः इति पृथक् पदं वर्तते, तस्य च अस्माभिः विग्रहः दृष्टः एव, नाम पदच्छेदः दृष्टः एव। इदानीम् अत्र समासः वर्तते बह्वचः इत्यस्मिन् पदे इत्यत्र, नाम अस्य पदस्य विग्रहः तत्र कर्तव्यः। बहवः अचः यस्मिन् सः बह्वच् इति उच्यते तत्र, तस्मात् बह्वचः इति कथयति। नाम व्याख्याता कथयति ठजिच्छेद इति उक्तमेव, अस्तु, ततः अपि पूर्वम् अत्र किं किम् अनुवर्तते इति पश्यामः। नीतौ च तद्युक्तात् इत्यस्मात्
इति सूत्रम् अनुकम्पायाम् इति च सूत्रमत्र अनुवर्तते। अतः व्याख्याता तत्र कथयन्नस्ति पूर्वसूत्रद्वयविषयः इति शेषपूर्णम्। पूर्वसूत्रद्वयविषये इति तत्र सप्तम्यन्तं ग्राह्यं ठज् भवति इति तदग्रे वक्ष्यति। किं तद् पूर्वसूत्रद्वयं तदेव अग्रे स्पष्टतार्थं कथयन्नस्ति। अग्रे सूत्रार्थमेव कथयन्नस्ति। सः सूत्रार्थः अस्माभिः पठिष्यते। मूले तु उक्तमेव पूर्वसूत्रद्वयविषये नाम शेषपूर्णेन सूत्रं व्याख्यातं वर्तते। तत्र प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतस्माच्च वा एते अपि सर्वे अनुवर्तन्ते। कथयति सूत्रार्थं व्याख्याता कथयन्नस्ति अनुकम्पायाम् इति नीतौ च तद्युक्तात् इति च सूत्रद्वयविषये। एवं खलु बह्वचः मनुष्यनाम्नः नाम मनुष्यवाचकः शब्दः कश्चन तादृशः यः बह्वच भवति। बह्वचो मनुष्यनाम्नः प्रातिपदिकात् ठज् वा स्यादित्यर्थः। नाम ठच् इति प्रत्ययः विकल्पेन भवति इत्यर्थः इति अस्य अर्थो भवति। विकल्पेन तर्हि पक्षे कः अर्थात् पक्षे कः प्रत्ययः इत्यर्थः इति कथयति व्याख्याता। एवं खलु अस्य उदाहरणम् अग्रे युगपत् दास्यते। ततः पूर्वम् अग्रिमं सूत्रं यदत्र उच्यमानं वर्तते तदपि द्रक्ष्यामः। उदाहरणदानात् पूर्वं नाम कांश्चन प्रत्ययान् उक्त्वा युगपत् उदाहरणानि वक्ष्यति। तर्हि अग्रे उच्यते सूत्रं वर्तते घनिलचौ च। सूत्रे द्वे पदे स्तः घनिलचौ इति एकं पदं च इति च अपरं पदं। च इति अव्ययपदं भवति। घञ्च इलच् च घनिलचौ इतरेतरयोगद्वन्द्वः भवति। प्रथमान्तम् इदं पदं च इति तु अव्ययं भवति। व्याख्याता कथयति तत्रैवेति मूले उक्तं खलु तत्रैव इति अर्थात् शेषपूर्णम् इदम्। एवं किल नाम तदेव बह्वचो मनुष्यनाम्नष्ठज् वा इति पूर्वसूत्रविषये इत्यर्थः। अतः तस्मात् सूत्रात् बह्वचः मनुष्यनाम्नः इत्यनयोः अनुवर्तनं नीतौ च तद्युक्तात् अनुकम्पायाम् इत्यनयोः च सूत्रयोः अनुवर्तनम् अत्र ज्ञेयम्। सूत्रार्थः उच्यते अधुना व्याख्यात्रा अनुकम्पायाम् इति नीतौ च तद्युक्तात् इति च सूत्रद्वयविषये बह्वचः मनुष्यनाम्नः घन् इलच् एतौ च प्रत्ययौ इत्यर्थः। सर्वोऽपि अर्थस्य विषयः यः गतसूत्रे विचारितः स एव अत्रापि वर्तते। परन्तु एकम् अवधानं कर्तव्यं बह्वच यच्छब्दस्वरूपं तस्मात् ठच् न परन्तु घन् अपि च इलच् एव इति अग्रे अनुपदमेव रूपेषु अस्माभिः अवलोकयिष्यते। समीचीनम्। इदानीं तत्र द्वितीयं सूत्रमपि दृष्टम्। इदानीम् अग्रे यानि उदाहरणानि प्रस्तौष्यन्ते तेषु उदाहरणेषु कश्चन विशेषः इतोपि अस्ति। अतः तं विशेषमपि आदौ एव उक्त्वा अग्रे ग्रन्थकारः उदाहरणानि प्रस्तौष्यति। अतः कोऽसौ विशेषः तदर्थम् अग्रिमं सूत्रं पठ्यमानं वर्तते ठाजादावूर्ध्वं द्वितीयादचः इति। समीचीनं। तत्र कथयति
ठाजादाौ तत्र सूत्रस्य पदच्छेदमादौ पश्यामः सर्वादौ। ठाजादौ सप्तम्यन्तं पदं भवति। ऊर्ध्वम् इति तत्र प्रथमान्तं नपुंसकलिङ्गे प्रथमान्तं पदं भवति। द्वितीयात् इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनं भवति। द्वितीयात् द्वितीयस्मात् इति उभयतः साधु भवति इति वयं तीयस्य विभाषाप्रकरणे तीयस्य ङित्सूपसङ्ख्यानम् इत्यत्र पठितवन्तः। ततः अचः इति उच्यते। इदं पञ्चम्यन्तं भवति। विग्रहः द्रष्टव्यः। ठाजादौ इति अस्ति खलु प्रथमः शब्दः सप्तम्यन्तः। तत्र आदौ अजादि इति शब्दस्य विग्रहः कर्तव्यः। अच आदिः यस्य सः अजादिः बहुव्रीहिः भवति। ठश्च अजादिश्च ठाजादिः। तस्मिन् ठाजादौ इति समाहारद्वन्द्वः भवति। तर्हि ठाजादिशब्दे समाहारद्वन्द्वः वर्तते। तर्हि नपुंसकलिङ्गवत् वारिणि इतिवत् ठाजादिनि इति कुतः न प्रयुक्तं? पुल्लिङ्गत्वं कुतः उच्यते? यतोहि समाहारे तु नपुंसकत्वम् एकवचनत्वमेव च भवति इति चेत् तत्र उच्यते सौत्रं पुंस्त्वं। नाम पुल्लिङ्गत्वम् अत्र सौत्रत्वात् साधनीयम् इति। एवं किल? तत्र इतः पूर्वम् अष्टाध्याय्यां द्वित्राणि सूत्राणि वर्तन्ते। यतः भवन्तः अवधानं कुर्वन्तु। घनिलचौच इति तृतीये पादे अत्र ऊनाशीतितमं सूत्रं। ठाजादावूर्ध्वम् इति तु त्र्यशीतितमं सूत्रं वर्तते। अतः अत्र इतः पूर्वम् अजिनान्तस्य उत्तरपदलोपश्च ततः लोपः इति आगच्छति। व्याख्याता अपि कथयिष्यति अग्रे। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतेषां तु अधिकारः अस्त्येव। महाविभाषा अपि सम्बध्यते। महाविभाषा नाम समर्थानां प्रथमाद्वा इत्यत्र पठिता वा इति रूपेण या विभाषा सा। अस्तु, किं कथयति व्याख्याता इति पश्यामः। आदौ कथयति अस्मिन् प्रकरण इति मूले पश्यन्तु। अस्मिन् प्रकरणे कस्मिन् प्रकरणे किमिदं प्रकरणं प्रचलति? कथयति अनुकम्पायां नीतौ च तद्युक्तात् इत्यस्मिन् प्रकरणे इत्यर्थः। कथयति अग्रे सन्निधानलभ्यमिदं। नाम सन्निधानं नाम सामीप्यं। सन्निधानवशात् इदं लभ्यते इति। नाम सन्निधिः वर्तते, नैकट्यं, सामीप्यं, सन्निधिः इति कथयामः खलु। समीपे स एव प्रसङ्गः वर्तते, तयोः एव प्रकरणं प्रचलति प्राधान्येन, सद्यः एव च, समीपे एव। अतः अस्मिन् प्रकरणे तौ एव खलु ग्राह्यौ अनुकम्पायां। तेव सूत्रे ग्राह्ये किल अनुकम्पायां नीतौ च तद्युक्तात् इति। अग्रे कथयति सन्निधानलभ्यमिदं। ततः कथयति सर्वमिति। मूले सर्वं लुप्यते। आदौ सूत्रार्थं पठामः। मूले अस्मिन् प्रकरणे यः ठः अजादिप्रत्ययश्च, नाम यः ठः नाम कः? ठच् प्रत्ययः केन विधीयते? बह्वचो मनुष्ये नाम्नष्ठज् वा इत्यनेन विकल्पेन खलु विधीयते। तर्हि अस्मिन् प्रकरणे यः ठः नाम ठच् प्रत्ययः अजादिप्रत्ययश्च, घन् इत्यपि अजादिः वर्तते, इलच् इत्यपि अजादिरेव वर्तते। घन् प्रायः तस्य स्थाने इयादेशः भवति खलु। अतः तस्यापि अजादित्वमेव वक्तव्यं। समीचीनम्।
कथयति अजादिप्रत्ययश्च तस्मिन् परे, नाम ठप् प्रत्ययः यदा परतः भवति, अजादिप्रत्ययश्च यः परतः भवति, अस्मिन् प्रकरणे यः उक्तः, तस्मिन् परे नाम तादृशे प्रत्यये परतः प्रकृतेः द्वितीयात् अचः ऊर्ध्वं, नाम प्रकृतिः या वर्तते नाम यस्याः प्रकृतेः एते विधीयन्ते, ठच् वा घन् वा इलच् वा, द्वितीयात् अचः, तस्यां प्रकृतौ द्वितीयः यः अच् अर्थात् स्वरः वर्तते, ततः ऊर्ध्वं सर्वं लुप्यते, सर्वस्यापि लोपः भवति इति भावः इति सूत्रस्य अर्थः। लोपः इति कुतः अनुवृत्त्या लब्धः, तत्र व्याख्याता कथयति ऊर्ध्वग्रहणादिदं लभ्यते, सर्वं लुप्यते, ऊर्ध्वं नाम लुप्यते इत्येतस्मिन् विषये तु कथयिष्यति, परन्तु आदौ कथयन्नस्ति सर्वम् इति, नाम सर्वम् इति अर्थः कुतः लभ्यते, कथयति ऊर्ध्वग्रहणादिदं लभ्यते, ततः ऊर्ध्वं यत्किमपि अवशिष्टं तत्सर्वं लभ्यते, सर्वं लुप्यते तस्याः प्रकृतेः, एवं खलु कथयति। अन्यथा आदेः परस्य इति परिभाषया द्वितीयाचः यः परः, नाम यदि ऊर्ध्वम् इति तत्र सूत्रार्थः न क्रियेत अथवा सूत्रे ऊर्ध्वम् इति न पठ्येत, तर्हि आदेः परस्य इति परिभाषया, नाम आदेः परस्य इत्यस्य परस्य यद्विहितं तत् तस्य आदेः भवेत्, ठाजात् द्वितीयादचः इत्येव यदि कथयेम ऊर्ध्वम् इति न स्यात्, कथयति द्वितीयात् अचः यः परः तद् कः उदाहरणेषु ज्ञास्यते, नाम द्वितीयः यः अच्, तस्मात् परतः यद् वर्तते, यद्व्यञ्जनं वर्तते, यः हल् वर्तते, अथवा द्वितीयात् परः यावानपि भागः तस्य शब्दः, नाम द्वितीयात् अचः परतः यावानपि भागः तस्य शब्दस्य अवशिष्टः वर्तते, तस्य आदेः एव स्यात् इति भावः, तस्य यः आदिः वर्तते तस्य एव लोपः स्यात्, परन्तु ततः अग्रे नाम द्वितीयः यः अच् तस्मात् परतः सर्वस्यापि लोपः अभीप्सितः इष्टः, एवं खलु। अतः कथयति तदेव अजनान्तस्य उत्तरपदलोपश्च इत्यतः अस्तु, नाम एतावता सूत्रार्थः उक्तः, इदानीं लोपः कुतः अनुवर्तते इति व्याख्यातः अधुना कथयन् अस्ति। अजनान्तस्य उत्तरपदलोपश्च इत्यतः लोपः इत्यनुवृत्तम् इह कर्मसाधनम् आश्रीयते, नाम कर्मभूतम् अत्र लोपः कर्मसाधनत्वेन आश्रीयते, नाम तस्य निवृत्तिः अपेक्षिता, तस्य सर्वात्मना तत्र अदर्शनम् अपेक्षितम्, अतः तद् अदर्शनाख्यं कर्म कर्तुम् अत्र लोपः आश्रीयते इति भावः, इति मत्वा आह लुप्यते। एवं खलु, वस्तुतः एवं न, अर्थान्तरम् अत्र कर्मसाधनत्वम् इत्यस्य ग्राह्यं किम्, कर्मप्रकृते किं वर्तते, ऊर्ध्वं यद् वर्तमानं वर्तते सर्वम् अपि तस्य लोपः भवति इति भावः, अतः लुप्यते, नाम एते लुप्यन्ते, नाम वयं लोपयामः यदा इमानि निमित्तानि लभ्यन्ते इति भावः, समीचीनम् इति सम्यक्तया अस्माभिः अस्यापि सूत्रस्य तत्र अर्थः ज्ञातः। अधुना तावत् एकैकम् उदाहरणं गृहीत्वा क्षन्तव्यः, अत्र रूपसिद्धिः अस्माभिः कर्तव्या वर्तते। त्रीणि अपि सूत्राणि सुष्ठुतया अस्माकं तत्र बुद्धौ सन्ति एव, उदाहरणेषु तेषां प्रवृत्तिः दर्शनीया। कथयति प्रथमम् उदाहरणं व्याख्याता इङ्गितं कुर्वन्नस्ति, देविक इति तत्र
अनुकम्पितो देवदत्तः देविकः इति कथयति। देवदत्तशब्दात् ठचि केन भवति? बह्वचो मनुष्यनामनष्ठज्वा। कुतः? यतोहि देवदत्तशब्दः बह्वच अस्ति। कथयति द्वितीयात् अचः परस्य, नाम देवदत्त ठच् इति स्थितिः वर्तते। देवदत्त ठ, देवदत्त इत्यत्र द्वितीयः अचकः वकारोत्तर, प्रथमः अच् वर्तते एकारः, दकारोत्तरवर्ती एकारः। द्वितीयः अच् वर्तते वकारोत्तरवर्ती, क्षन्तव्यः, सत्यं, वकारोत्तरवर्ती अकारः। तस्मात् परतः सर्वमपि लुप्यते, सर्वस्यापि लोपः जातः। तर्हि देव, तदनन्तरं दत्त इति एतावान् यः भागः वर्तते तस्य लोपः भवति। तदेव कथयति द्वितीयादचः परस्य दत्तशब्दस्य लोपे इकादेशे रूपं, नाम लोपे सति इकादेशः भवति इति। एवं खलु? नाम ठ इत्यस्य स्थाने इकादेशः भवति। तदनन्तरं तदेव यस्य चेत्यनेन अकारस्य लोपः, देव इत्यत्र विद्यमानस्य अकारस्य अपि लोपः भवति। देव इक, देविका सुप्रत्ययः सस्य ऋत्वविसर्गे सति देविकः इति प्रयोगः सिद्धः भवति। अनुकम्पितः देवदत्तः इति अर्थः अनुकम्पायां नीतौ च तद्युक्तात् इति आभ्यां सूत्राभ्यां यथा योग्यत्वम् अथवा यथा योग्यं सः अर्थः लभ्यते। समीचीनम्। अग्रे कथयति देवीय इति मूले देवीयः इति उदाहरणमपि अस्ति खलु। कथयति देवदत्तशब्दात् घनि अर्थात् घनिलचौच इत्यस्य इदम् उदाहरणं। बह्वचो मनुष्यनां नष्ठज्वा इत्यस्य तु दृष्टम्। एवं खलु। परन्तु सत्यं बह्वचो मनुष्यनामनष्ठज्वा इत्यत्र पक्षे कप्रत्ययः भवति इत्यपि उक्तं वर्तते। तस्यापि उदाहरणं यथाक्रमम् अग्रे आगमिष्यति, पठिष्यामः। कथयति देवदत्तशब्दात् घनी, नाम घन् प्रत्यये परतः दत्तशब्दस्य लोपे, दत्तशब्दः यः वर्तते तस्य लोपे सति इयादेशे रूपं, लोपे इयादेशे च इदं रूपं भवति इति। अत्रापि तदेव ठाजादावूर्ध्वं द्वितीयादचः इति तु सर्वत्र प्रवृत्तिं प्राप्स्यति एव। एवं खलु। ठप्रत्ययपरतः अजादिप्रत्ययपरतश्च, अतः देव इय यस्य चैतन्येन अकारलोपः, देवीय सुप्रत्ययः सस्य ऋत्वविसर्गे सति देवीयः इति प्रयोगः च अत्र सिद्धः भवति। समीचीनं। ततः कथयति देविल इति मूले देविलः इति उदाहृतं किल। अत्रापि तदेव अनुकम्पितः देवदत्तः देविलः अपि भवति। इलच् प्रत्ययपक्षे इदं रूपं वर्तते। कथयति इलचि दत्तशब्दस्य लोपः, देव इल यस्य चैतन्येन अकारलोपः, देवु इल देविल इति सिद्ध्यति वा न? अग्रे कथयति देवदत्तका अयं तु ठप्रत्ययोऽपि नास्ति अजादिरपि नास्ति, अतः ठाजादावूर्ध्वं द्वितीयादचः इत्यस्य प्रवृत्तिः न भविष्यति। तत्रैव व्याख्याता कथयति खप्रत्यये सति ठाजाद्यभावान् दत्तपदलोपः इति। नाम प्रकृते कप्रत्यये सति ठाजाद्यभावात्, नाम ठादिः नास्ति अजादिः नास्ति, अतः दत्तपदस्य लोपोऽपि न भवति। एवं खलु। कथयति अग्रे इदानीं रूपम् उदाहरणमत्र वर्तते। बह्वच्कात् इदम् एकम् उदाहृतम् अग्रे अस्ति। वायुशब्दविषये तत्र कथयति वायुकः, तत्र नाम
अनुकम्पितः वायुदत्तः वायुदत्तकः। मूले तत्र पश्यामः। अनुकम्पितः वायुदत्तः वायुकः कश्चन वर्तते वायुदत्तः इति तस्य नाम। सः अनुकम्पितः इत्यस्मिन् अर्थे तत्र वायुकः इति रूपं भवति। तदेव कथयति व्याख्याता। शब्दात् दत्तशब्दस्य लोपः। एवं खलु। तत्र ठच् प्रत्यये परतः भवति। ठच् ग्राह्यः आदौ तदेव बफचो मनुष्याणां नष्ठज् वा इत्यनेन ठचि सति इदं रूपम्। एवं खलु। अतः वायुदत्त ठ दत्त इत्यस्य लोपः वायुठ इति लभ्यते। कथयति उकः परत्वात् नाम वायु इत्यत्र अन्ते उकारः वर्तते, उगन्तत्वं वर्तते। अतः सूत्रमस्माभिः पूर्वं पठितं वर्तते। किं तद् इसुसुक्तान्तात् कः। समीचीनं। कथयति उकः परत्वात् ठस्य कः नाम ठ स्थाने कादेशः भवति। अतः वायुकः सुप्रत्ययः सस्य ऋत्विसर्गे सति वायुकः इति रूपं सिद्धं भवति। सम्यक्। कथयति अग्रे नन्विकादेशे सति देविक इत्यत्र देविकः इति वर्तते खलु। यद्रूपम् अस्माभिः साधितं तद्विषये किमपि कथयन् अस्ति। कथयति ननु इकादेशे सति देविक इत्यत्र देवदत्त इत्यस्मात् ठप् प्रत्यये परतः यद्रूपम् अस्माभिः साधितं तद्विषये उच्यते। देविका इत्यत्र अजादित्वादेव सिद्धे। एवं खलु। अजादित्वादेव सिद्धिः भवति खलु। ठाजादावूर्ध्वं द्वितीयादचः कुतः वक्तव्यम्? अजादावूर्ध्वं द्वितीयादचः इति वक्तव्यम्। वा न वा? तदेव कथयन् अस्ति। अजादित्वादेव सिद्धे ठग्रहणं व्यर्थम्। एवं खलु। ठग्रहणं व्यर्थं, तस्य प्रयोजनं नास्ति इत्यतः आह किमाह ठग्रहणमिति मूले पश्यामः। ठग्रहणम् उको द्वितीयत्वे कविधानार्थम् इति वर्तते। भोः ठग्रहणं व्यर्थं नास्ति। अतीव विचिन्त्य कस्यचित् विषयस्य कथनाय सूत्रकारेण अत्र ठग्रहणं कृतं वर्तते इति भावः। समीचीनं। कथयति कृते एव ठग्रहणे नाम तत्र ठग्रहणम् उकः द्वितीयत्वे विधानार्थम् इत्यस्य वार्तिकस्य अर्थः अत्र अस्माभिः सम्यक्तया द्रष्टव्यः वर्तते। नाम द्वितीयः यः अच् वर्तते द्वितीयत्वे सः अच् नाम अत्र वार्तिकस्य अर्थः कः नाम ठ ग्रहणमत्र कुतः कृतं वर्तते नाम द्वितीयाच्त्वेन नाम द्वितीयः अच् यः वर्तते सः उक् प्रत्याहारस्थः यदि भवति तर्हि तदा ठप् प्रत्ययस्य इसुसुक्तान्तात् कः इत्यनेन लोपः यथा स्यात्। क्षन्तव्यः। इसुसुक्तान्तात् कः इत्यनेन कादेशः यथा स्यात्। कादेशः अत्र उद्देश्यं वस्तुतः। कादेशविधानार्थम् अत्र वस्तुतः ठग्रहणं कृतं वर्तते। कुतः? ठग्रहणाभावे किं कादेशः न स्यात् वा इति चेत् न भवति। किमर्थं न भवति तद् पश्यन्तु। व्याख्याता कथयन् अस्ति सरलतया। कथयति कृते एव ठग्रहणे नाम ठग्रहणं क्रियते इति कृत्वा एव अथवा ठग्रहणसामर्थ्यादेव वायुशब्दात् परस्य दत्तशब्दस्य नाम वायुदत्त इत्यत्र अनुकम्पितः वायुदत्तः वायुकः इत्यत्र वायुशब्दात् परस्य दत्तशब्दस्य ठावस्थायामेव नित्यत्वात् लोपे नाम ठावस्थायामेव तस्य लोपः भवतु इति। वा न वा? लोपे कृते ठस्य उकः परत्वात् कादेशः सिद्ध्यति। ठ यः वर्तते तस्य उकः परत्वात् उक् कः वायु तस्मात् परत्वात्
ठ इत्यस्य इसुसुक्तान्तात् कः इत्यनेन लोपः सिद्ध्यति। नैव कादेशः सिद्ध्यति। एवं खलु। यदि एवं न क्रियेत नाम ठच् ग्रहणं न क्रियेत तर्हि किं स्यात् तदेव कथयति। अन्यथा नाम ठज् ग्रहणाभावे इकादेशे कृते नाम ठस्थाने नाम वायुदत्त इका अस्यां क्षन्तव्यः वायुदत्त ठ अस्याम् अवस्थायाम् इकादेशः भवति। कथयति अजादित्वं पुरस्कृत्य नाम सूत्रं यदि एतावदेव अस्ति अजादावूर्ध्वं द्वितीयादचः अजादित्वं पुरस्कृत्य दत्तशब्दस्य लोपे सति दत्तशब्दस्य लोपः अपि तत्र भवेत् तस्मिन् लोपे सति वायु इक इति स्थिते एवं खलु का स्थितिः तर्हि लप्स्यते वायु इक इति कथयति ठस्याभावात् तदा चेत् ठकारः एव परतः न लभ्यते खलु ठ इति इत्येव न लभ्यते परतः खलु कादेशः न स्यात् कादेशस्य प्रवृत्तिः तत्र न भवेत् ओर्गुणः इति प्रवर्तेत वायो इक अवादेशः वायव इक वायविक इति अनिष्टं रूपं स्यात् रूपं तु किमपेक्षितं वायुकः कृते तु ठजग्रहणसामर्थ्यात् ठचि परतः एव दत्तशब्दस्य लोपः भविष्यति तदनन्तरम् उकः परत्वं ठचः लप्स्यते तस्य ठस्येकः इति सूत्रं प्रबाध्य इसुसुक्तान्तात् कः इत्यनेन कादेशोऽपि भविष्यति इति भावः। समीचीनम्। अग्रे कथयति अग्रे केचन इतोपि विचाराः विशिष्टाः सन्ति। न च स्थानिवत्वाद् इकस्य ठत्वं शङ्क्यं। भोः पूर्वपक्षी कथयति इकादेशं करोतु चिन्ता नास्ति ठाजादावूर्ध्वम् इत्यत्र ठचि परतः एव तत्र दत्तशब्दस्य लोपः भवतु एतदर्थं ठज् ग्रहणं कर्तुमिति नास्ति। अजादावूर्ध्वं द्वितीयादचः इत्येतावदेव सूत्रं कृत्वा ततः परं ठस्य स्थाने इकादेशं करोतु स्थानिवद्भावेन ठस्य इकादेशः भविष्यति। क्षन्तव्यः इकादेशे ठज् धर्मः अनुक्रान्तः अथवा अतिदिष्टः भविष्यति अतः इके ठज् बुद्धिं कृत्वा अस्य इकः एव कादेशं करोतु इसुसुक्तान्तात् कः इत्यनेन वायुकः इति सेत्स्यति खलु इत्येतत् तथा न शङ्कनीयं तदेव तस्य पूर्वपक्षिणः कृते उच्यमानं वर्तते। न च स्थानिवत्वात् इकस्य ठत्वं शङ्क्यं नाम अस्य इकस्य ठत्वं न शङ्क्यं न शङ्कनीयं। कुतः कथयति ठस्येकः इत्यत्र स्थान्यादेशयोः अकारः उच्चारणार्थः इति पक्षे नाम पक्षद्वयं तत्र अस्ति तच्च पक्षद्वयम् अस्माभिः ठस्येकः इत्यत्रैव सूक्ष्मतया श्रुतमस्ति भवन्तः स्मरेयुः। ठ इत्यत्र अकारः उच्चारणार्थः तस्य स्थाने विधीयमानः यः इकादेशः सोऽपि उच्चारणार्थः तदेव कथयति ठस्येकः इत्यत्र स्थान्यादेशयोः अकारः उच्चारणार्थः इति पक्षे एवं खलु अस्मिन् पक्षे तर्हि ठ इत्यत्रापि यदि तत्र अकारम् उच्चारणार्थकं स्वीकृत्य इकादेशे तु उच्चारणार्थकं न स्वीकृत्य इति यः पक्षः वर्तते तं पक्षं यदि आश्रित्य व्याख्यानं कुर्मः तर्हि अल्विधिः तत्र वर्तते अल्विधौ तु स्थानिवद्भावः न भवति। अपरस्मिन् पक्षे कदाचित् सङ्गतिः स्यात् अङ्गीकुर्मः भवतः पक्षः युज्येत परन्तु अयमपि खलु पक्षः वर्तते कथयति इति पक्षे अल्विधित्वात् अल्विधौ स्थानिवद्भावो न भवति किञ्च अस्तु अयं पक्षः तथा शिथिलः वर्तते इति कृत्वा अपरमपि स्वीकरोतु सन्निपातपरिभाषाविरोधः च सन्निपातलक्षणः विधिः अनिमित्तं भवति तद्विघातस्य एवं खलु देवदत्त इति आदाय लब्धः यः इकादेशः आदौ तस्य सन्निपातेन लब्धः यः इकादेशः सः तस्य विघातकः न भवति। एवं खलु
सन्निपातपरिभाषाविरोधाच्च इति भाष्ये स्पष्टम्। अयं विषयः भाष्ये उक्तः अस्ति भोः। सन्निपातलक्षणः विधिः अत्र कः? यदि इकादेशं कुर्मः तर्हि देवदत्त क्षन्तव्यः वायुदत्त ठस्य इकादेशः केन? ठस्येकः इत्यनेन। ठस्येकः इत्यत्र विशेषेण निमित्तं किमपि उच्यते वा? कथं सूत्रार्थः अस्माभिः दृष्टः आसीत्? तत्र अङ्गात् परस्य ठस्य इकादेशः स्यात्। आम्, अधुना स्पष्टता जाता। अङ्गमपेक्षितं खलु? एवं खलु? तर्हि तस्य अङ्गस्य विघातकत्वं कथं स्यात्? तस्य न स्यात्। अतः ठप्रत्ययः ठावस्थायामेव तत्र दत्तलोपनीयः। वस्तुतः ठावस्थायामपि सन्निपातपरिभाषा न प्रवर्तेत, परन्तु तत्रापि तत्र परिभाषायाः अनित्यत्वपक्षम् आश्रित्य तत्र समन्वयनं कर्तव्यं। कुतः? किमर्थमिदं सर्वमपि इति चेत् वायुकः इत्येव खलु प्रयोगः अपेक्षितः। वायुकः इत्यस्य प्रयोगस्य सिद्ध्यर्थम् इदं सर्वमपि उच्यमानं वर्तते। अन्यथा वायविकः इत्यादीनि अनिष्टानि रूपाणि भवन्ति इति भावः। अग्रे कथयति पितृकः इति अनुकम्पितः पितृदत्तः कश्चन वर्तते। पितृदत्तः तत्र कथयति पितृशब्दात् पितृदत्तशब्दात् अचि क्षन्तव्यः पितृदत्तशब्दात् ठचि दत्तशब्दस्य लोपे उकः परत्वात् ठस्य कः उकः परत्वात् अयं ठः वर्तते तस्य कादेशः भवति इति तत्र उच्यते। समीचीनं। पितृका सुप्रत्ययः सस्य ऋत्वविसर्गे सति पितृकः इति प्रयोगः तत्र सिद्धः भवति। सम्यक्। ततः आम् एतत् सूत्रगतः विशेषः कश्चन पठितः। अग्रे किं कथयन्नस्ति? अथ चतुर्थादनजादौ वा लोपः पूर्वपदस्य च अप्रत्यये तथैवेष्टः वर्णाल्ल इलस्य च इति वक्ष्यमाणश्लोकवार्तिकं भङ्क्त्वा भञ्जो आमर्दने इत्यस्य क्त्वा प्रत्ययान्तं भवति। भङ्क्त्वा नाम तत् अत्र आमर्दनं नाम तस्य वाक्यशः खण्डशः लघु लघु वाक्यानि कृत्वा श्लोकवार्तिकस्य भङ्क्त्वा चतुर्थादच इत्येतद्व्याचष्टे। इदं वार्तिकं मूलेऽपि वक्ष्यति अग्रे। नाम एतस्य वार्तिकस्य पूर्णतया व्याख्यानं कृत्वा अस्य वार्तिकस्य अन्वयमुखतया लघूनि वाक्यानि निर्माय सोदाहरणं व्याख्याय ततः परम् इदं वार्तिकं मूले अपि पठिष्यति। परन्तु व्याख्यातरा स्पष्टतार्थं तत्र आदौ एव उक्तं। नाम इतः अग्रे त्रिचतुराणि यानि वार्तिकानि उच्यमानानि सन्ति तानि वार्तिकानि नाम भाष्ये पठितस्य श्लोकवार्तिकस्य एव तत्र व्याख्याभूतानि वर्तन्ते अथवा तथैव निर्गतानि वर्तन्ते इति भावः। सम्यक्। तानि च वार्तिकानि कानि सम्भवन्ति अथवा कथम् अस्य श्लोकवार्तिकस्य व्याख्यानं कुर्वन् अस्ति एषः व्याख्याता तत् वयम् अग्रिमे पाठे अत्र पठिष्यामः। अद्यतनपाठः अस्माभिः अत्रैव उपसंह्रियते। अत्रैव वयं मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्रागिवीयप्रकरणस्यास्य अस्माकं क्रमे तत्र 12 एषः पाठः सम्पन्नतां गतः। अग्रिमप्रकरणे वयं
श्लोकवार्तिकस्य खण्डशः वार्तिकानि यानि कृतानि वर्तन्ते तानि आदाय पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः।